माननीय मुख्य अतिथि आदरणीय शिक्षिका मम प्रिय मित्राणि च सर्वेभ्यः सप्तसप्ततितमस्य गणतन्त्र दिवस हार्दिका शुभाशय। अद्य जान्युवारि मासस्य षड्विंशतिः दिनाङ्कः अस्ति। अस्मिन् नवे दिने अस्माकं संविधानं प्रवर्तितम् अभवत्। भारतः एकं प्रभुत्वसम्पन्नः गणतन्त्रराष्ट्रं भारतम्। देशभक्तिपरं धर्मः राष्ट्रसेवापरं तपः। वये सर्वे मिलित्वा कुर्यां भारतं महतः। प्रिय मित्राणि, गणतन्त्रस्य अर्थः अस्ति जनताया शासनम्। अस्माकं संविधानं विश्वस्य विशालतमं लिखित संविधानम् अस्ति। अद्य एतत् अस्माकं समानाधिकारं ददाति। अद्य वयं दानवीरान् स्मरामः। अयि भारतस्य स्वतन्त्रतायै स्वजीवनस्य समर्पितवन्तः। अतः वयं प्रतिज्ञा कुर्मः। अतः वयं सुशिक्षिता अनुशासिता च भूत्वा विश्वगुरु करिष्यामः। पुनरेकवारं जयतु भारतं, जयतु संस्कृतं। धन्यवादः।